हे परिताशः उद्विदः देवानो यथा सदृदशन् प्रायुभिरक्षितारो दिवि दिवे ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न अक्षरष्टनेमिः स्वस्ति नः बृहस्पतिर्दधातुः ॐ प्रकृतश्वमृतृकृष्णमातरः सभं व्यावानुविद्धेषु जगमयम् भगिनीजिभ्यामनवसुरचक्षो विश्वेनु देवाय विसागवन्नः ॐ दौः शान्तिरन्तरचुगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोपदः शान्तिः वनस्पतेर्शान्तिर्विश्वे देवः शान्तिः ब्रह्म शान्तिः सर्वगं शान्ति शान्तिरेव शान्तिः सामा शान्तिरेधिः ॐ सुशान्तिरभवतः ॐ सुमुखस्य दन्तस्य कपिलो वज्रकर्णकः लम्बोदरस्य